पत्रं पुष्पं फलं तोयम् यो मे भक्त्या प्रयच्छते तदहं भक्त्युपहृतम् अश्नामि प्रयतात्मनः पत्रम् पुष्पं फलं तोयम् यः मे भक्त्या प्रयच्छति तत् अहम् भक्ति उपकृतम् अश्नामि प्रयत आत्मनः पत्रं पुष्पं फलन्तोऽयम् पत्रं पुष्पम् फलन्तोऽयम् यो मे भक्त्या प्रयच्छति यो मे भक्त्या प्रयच्छति तदहं भक्त्युपहृतम् तदहं भक्त्युपहृतम् अष्टामि प्रयतात्मनः अष्टामि प्रयता पत्रं पुष्पं फलन्तो यै यो मे भक्त्या प्रयच्छति पत्रं पुष्पं फलन्तो यै यो मे भक्त्या प्रयच्छति तदहं भक्त्युपहृतमश्नामि प्रयतात्मनः तदहं भक्त्युपहृतम् अश्नामि प्रयतात्मनः पत्रं पुष्पं फलन्तो यै यो मे भक्त्या प्रयच्छति तदहं भक्त्युपहृतमश्नामि प्रयतात्मनः पत्रं पुष्पं फलन्तो यै यो मे भक्त्या प्रयच्छति तदहं भक्त्युपहृतम् अश्नामि प्रयतात्मनः